श्रीबटुकभैरवाय नमः। ध्यानं वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम्। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्त जनप्रिय बटुको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्रमः वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम्। ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः
शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्रमः वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये निवेदयामि नमः। ॐ सं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्रमः वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपुद्दुद्धारणबटुकभैरव प्रीतये समर्पयामि नमः।
ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक् वन्दे बालं स्फटिकसदृशं कुन्तलोलासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ सं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः
धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्रमः वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतेः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्रमः वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः।
ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गल्लोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक् वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् ॐ लं पृथिवीतत्त्वात्मकं गन्धं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वं तत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युद्धारणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गल्लोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्त शान्तजनप्रिय बटको बट्टु एषश्च खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डः विभूषणः बलिभुग्नाथो बालो बालपराक्